वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमासासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिकमम्बुजदल विपुललोचनोद्धारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् ये तत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमासासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिकमम्बुजदल विपुललोचनोद्धारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् ये तत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमासासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिकमम्बुजदल विपुललोचनोद्धारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् ये तत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति।
वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमासासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिकमम्बुजदल विपुललोचनोद्धारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् ये तत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमासासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिकमम्बुजदल विपुललोचनोद्धारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् ये तत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमासासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिकमम्बुजदल विपुललोचनोद्धारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् ये तत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति।
वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिकमम्बुजदल विपुललोचनोद्धारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् ये तत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति। वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्छं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासि मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिकमम्बुजदल विपुललोचनोद्धारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् ये तत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग् भवति।